जब जुड़े लोग से लोग, वोट से वोट बने, तब लोकतंत्र का सिस्टम। मतदाता जुड़ते जाए बने तब ऐसा नया कनेक्शन। मतदाता जंक्शन, हैशटैग मतदाता जंक्शन, मतदाता जंक्शन, हैशटैग मतदाता जंक्शन। स्वराज से मेरा तात्पर्य लोगों की सहमति से बनी भारत सरकार से है, जो कि सबसे बड़ी संख्या में वयस्क आबादी, पुरुष या महिला, मूल जनित या आदिवासी हैं, जिन्होंने राज्य की सेवा में शारीरिक श्रम द्वारा योगदान दिया है। मतदाता के रूप में अपना नाम दर्ज कराने का कष्ट उठाया। सम्प्रति महात्मा गान्धिनः शब्दाः आकर्णिताः। स एतत् कथ्यं स्वतन्त्रतायाः बहुवर्षाणि प्रागेव उक्तवान्। तस्य इमं स्वप्नं यथार्थीकृतवान् नः संविधानं, यो संवदति सार्वभौमिक वयस्क मताधिकार विषये, अर्थात यच्च विना जाति, धर्म, लिंग, भाषा, समुदाय, वर्ग, संप्रदायम अस्मभ्यं समं मताधिकारं ददाति। अब मतदाता एक साथ मिलने सी अलख जगाएंगे, बिन लुभाव के बिन दबाव के अपना बटन दबाएंगे। सब मतदाता एक साथ मिल ऐसी अलख जगाएंगे, बिन लुभाव के बिन दबाव के अपना बटन दबाएंगे। अयि बान्धवाः, श्रूयताम् अद्य द्वयोः युवमतदात्रोः रूहि ज्योतिः इत्यनयोः मनसि समावेश्य सौगम्य विशिष्टस्य निर्वाचनस्य विषये केचन प्रश्नाः समुत्तिष्ठन्ते। तत् श्रूयतां तयोः संवादः। आगच्छन्तु मित्राणि, शृण्मः तयोः संवादः। अद्यतनीयो योगः नितान्तं सुखदमभूत्। अहं महतीम् ऊर्जस्विताम् अनुभवामि। इमां नवोर्जसं यथास्थानपि अधुना प्रयुङ्क्ष्व। कोऽभिप्रायः? अयं च अभिप्रायः रूहि, किं त्वया मतदानसूच्यां स्वनामाङ्कनं निरीक्षितम्? आं ज्योतिमहाभागा, पञ्जीकृतं मया स्वनाम। मम नाम मतदातॄणां सूच्यां वर्तते। मतदातृसहायभूतेन ऐप् माध्यमेनापि निश्चयीकृतमस्ति। तथा च ममेदं प्रथमं मतदानं भविष्यति। अतएव प्रथममतदानं न कथमपि परिहर्तव्यं। किं जानासि रूहि, अद्य जनसञ्चारकालेऽपि जनाः न जानन्ति यत् 18 वर्षवयसो न प्रतीक्षितव्यं, किन्तु 17 वर्षदेशीयत्वेनैव मतदातारः पञ्जीकरणं कारयितुं शक्नुवन्ति, येन 18 वर्षवयसि सति मतदानाय अर्हता भूयात्। अये नववयसां यूनां कृते अत्यन्तं हितकरमिदं। न केवलं यूनां कृते, अपि तु भारतीयनिर्वाचनायोगः प्रत्येकं मतदातृजनस्य हिताय प्रयतते, येनास्माकं देशस्य निर्वाचनं सर्वसमावेशी सर्वसुगमं च भवेत्, येन प्रत्येकं सम्प्रदायः, लिङ्गः, जातिः, धर्मः, भाषा, धनाढ्या अनाढ्या, शिक्षिताः अशिक्षिताश्च इत्यादयो अस्मिन् समाविष्टा भवेयुः। अहो, कुत एतावती ज्ञानसम्पदा समर्जिता? निजमहाविद्यालयस्य निर्वाचनशिक्षासमुदायात्। अस्तु, किन्तु इदं तावत् कथ्यतां तृतीयलिङ्गानाम्, आदिवासीनां, दिव्याङ्गजनानां, वरिष्ठजनानां कृते किं कृतं वर्तते? अवधेहि तावत् भारतीयनिर्वाचनायोगस्य अयं प्रयासो वर्तते यत् एकोऽपि मतदाता न त्यक्तो भवेत्, सर्वेषां नामानि मतदानसूच्याम् अंकितानि स्युः। अतः पञ्जीकरणस्य प्रक्रिया सरलीकृता अस्ति। किमेतत् जानासि? मतदातॄणां पञ्जीकरणप्रपत्रे नवोत्तर-2000 परिवर्तनं विधाय अन्ये इति रिक्तप्रविष्टिः संयोजिता आसीत्, यच्च सर्वोच्चन्यायालयस्य आदेशानुसारं 14-2000 परिवर्त्य तृतीयं लिङ्गम् इति कृतम्। अतः अधुना मतदातॄणां पञ्जीकरणप्रपत्रे तृतीयलिङ्गस्यापि रिक्तप्रविष्टिः तेषां मतदानाय भवति। तथा च दिव्याङ्गबन्धूनां, वयोवृद्धानां पञ्जीकरणक्रमाङ्कार्थं मतदानसौविध्यार्थम् एकल ऐप् वर्तते, सक्षम ऐप्। हन्त सखी ज्योतिः, महाविद्यालयस्य गोष्ठ्यामपि सूचितम् आसीत् यदधुना वर्षे 4 वारं मतदातृ पञ्जीकरणम् अन्तर्जालीयेन अथवा हस्तलिखितेन वा प्रपत्रं षड् पूरयितुं शक्नुवन्ति। सत्यमुक्तं सखी।
अद्य मद्गृहे स्वक्षेत्रस्य BLO अर्थात् मतदानशालाधिकारिणः समागच्छन्ति। मया तेभ्यः पितामहस्य विवरणं देयमस्ति स्वगृहस्थितं मतदानाय। गृहस्थितमतदानम्? आम्, त्वमपि गृहम् आगच्छ, अपि च अद्यैव सुगमनिर्वाचनस्य सकलसूचना मतदानशालाधिकारिणो गृह्णीमः। अथ किमिति विलम्बः? चलावः सखि। ज्योति महोदय, एतद् 12D प्रपत्रमस्ति। इदं तावत् प्रपूर्य स्वपितामहस्य कृते गृहस्थितमतदानसुविधायै आवेदयत। अस्तु, किं वरिष्ठा नागरिका गृहस्थितत्वेनैव आवेदयितुम् अर्हन्ति? तथेति पुत्री, 85 वर्षाधिकायुषो वरिष्ठाः जनाः तथा च 40% विकलाङ्गिताः दिव्याङ्गजनाः डाकमतपत्रस्य माध्यमेन गृहादेव मतदानस्य विकल्पं चेतुं शक्नुवन्ति। अद्भुतम्! वस्तुतो निर्वाचनम् अतीव सुगमं वर्तते। सत्यमेव रूहि। मम एकः प्रश्नः अस्ति। यत्र न राजमार्गो अस्ति न यातायातं वर्तते, तत्र कथं निर्वाचनं सुगमं कार्यते? वत्से, मम प्रशिक्षणकाले अहं तादृशैः मतदानशालाधिकारिभिः मिलितोऽस्मि, ये भूमिमार्गेण गत्वा पर्वतान् आरुह्य नौभिः नदीः सन्तीर्य अरण्यम् अतिक्रम्य मतदातॄन् सम्प्राप्ताः। तादृशान् दुर्गममार्गान् विपदश्च साक्षात्कृत्य एतादृशेषु स्थलेषु मतदानशालाधिकारिभिः कर्मचारिभिश्च पोलिङ्ग् बूत् अर्थात् मतदानस्थलस्य निर्माणं विहितम्। अहम् अत्यन्तं गौरवान्वितम् अनुभवामि। महोदय, अहं श्रुतवती यत् बहुभिः जनजातिभिः 14-2000 वर्षे लोकसभानिर्वाचनेषु प्रथमवारं मतदानं कृतमासीत्। सत्यमुक्तं। नैका जनजातयः विशेषरूपेण PVTG अर्थात् अतिसंवेदनशीलजनजातिसमूहान् मतदातृसूच्यां समावेष्टुं प्रत्येकं प्रयासः विधीयन्ते। यतस्तदेव वयं वक्तुं शक्नुमो यत् निर्वाचनं समावेशी सुगमं च वर्तते। आम्, क्षेत्रस्य सर्वे अर्हाः मतदातारः अपि ते महिलाः, पुरुषाः, तृतीयलिङ्गाः, वरिष्ठनागरिकाः, दिव्याङ्गजनाः वा भवन्तु, समेषां नाम मतदातृसूच्यां भवेत् इति वयं प्रयतामहे। यदा सर्वेषां भागग्रहणं भविष्यति तदा वयं वस्तुतः लोकतन्त्रस्य महापर्व मानयिष्यामः। गाँव-गाँव और शहर में ये अभियान चलाएंगे। हर एक वोट बहुमूल्य है, सबको ये बतलाएंगे। हर चुनाव में वोट डाल के, हर चुनाव में वोट डाल के अपना फर्ज निभाएंगे, अपना फर्ज निभाएंगे, अपना फर्ज निभाएंगे। हम हैं जागरूक मतदाता, हम हैं जागरूक मतदाता। मित्राणि, एते रूहिः, ज्योतिः, BLO इत्यादयः कथनोपकथनैर्महतीं ज्ञानराशिं वितरन्ति। अहमपि एतद् विज्ञापयितुमिच्छामि यत् 14-2000 वर्षे लोकसभानिर्वाचनेषु अण्डमाननिकोबारद्वीपेषु निवासिनी पाषाणयुगस्य अन्तिमा विज्ञाता जनजातिः शोम्पेन् जनजातिः प्रथमवारं मतदानं कृतवती। तथा च EVM यन्त्रं द्रष्टुम् एतेषाम् उत्कण्ठा मनोभिरामा आसीत्। अस्तु, पुनरेकवारं चलामः ज्योतिर्गृहे, यत्र चर्चा अनुवर्तमाना वर्तते। महोदय, विज्ञापयतु अस्मान् यत् निर्वाचनायोगस्य के नूतनाः प्रयासाः सन्ति येन अधिकाधिकं जनाः मतदानाय प्रयतेरन्। पश्यतु, मतदाता मतदानसमये सुखानुभूतिं कुर्यात्, अतः मतदानसौविध्याय प्रचेष्टामहे। मतदानशाला अधुना निवासानां समीप एव स्थाप्यन्ते। दिव्याङ्गजनेभ्यः वरिष्ठजनेभ्यः मतदानशालापर्यन्तं यानसुविधा प्रदीयते। तेषां पङ्क्तिः अपि पृथक् भवति। दिव्याङ्गजनेभ्यः चक्रासन्दिका, आरोहण अवरोहण मार्गः, तत्रैव प्रत्येकं शालां निकषा स्वयं कार्यकर्तारः अपि भवन्ति, सहायता कक्षोऽपि भवति। अपि च श्रूयतां, महिलानां पुरुषाणां पङ्क्तिः अपि पृथक् अस्ति। महिलानां शिशुभिः सह साहाय्यं कर्तुं शिशुशाला अपि भवति। प्राथमिकोपचारमञ्जूषा, चिकित्सामञ्जूषा अपि वर्तते। शौचालयस्य, पेयजलस्य, आसन्दीनां च व्यवस्था भवति।
प्रसीदामः वयम् एतत् ज्ञात्वा। अपि च किम् अस्मादृशानां प्रथममतदातॄणां कृते किमपि विशिष्टं कृतं वर्तते? भोः, प्रथममतदातॄणां मतदानं चिरस्मरणीयं कर्तुं मतदानशालायां स्वयं चलच्चित्रस्थलानि निर्मीयन्ते, तेषां स्वागतं विधीयते। वाह, वयमपि मतदानं करिष्यामः, स्वयं चित्रं च ग्रहीष्यामः। महोदय, अहं महिलाप्रबन्धितमतदानशालाविषयेऽपि अपठम्। यथार्थं पठितवती भवती। महिलाभिः, दिव्याङ्गबन्धुभिः, युवभिः सञ्चालिताः प्रबन्धिता मतदानशालाः सम्प्रति निर्मीयन्ते। एतस्य लक्ष्यं समावेशिताया दिग्दर्शनम् उत्साहवर्धनं च अस्ति। अपि च बाला एतादृशेषु स्थलविशेषेषु पञ्जीकृताः मतदातारः अपि मतं प्रदातुं प्रयान्ति। आम्, मतदानशाला तु भूष्यते, समाचारपत्रेषु पठितवती अहं। सत्यं, जनजातीयक्षेत्रेषु मतदानाय तथा च आत्मीयत्वं च अनुभवयितुं तत्रत्याभिः प्रचलितचित्रकलाभिः वस्तुसज्जाभिः मतदानकेन्द्राणि सज्जीक्रियन्ते। महोदय, वयं गौरवान्विताः स्म स्वदेशस्य निर्वाचनप्रक्रियया। निस्सन्दिग्धं, तदेवास्ति एतद्देशस्य गर्वं निर्वाचनपर्व। देशस्य गर्वं निर्वाचनपर्व। अहो, एषा चर्चा तु विविधाभिः ज्ञानसम्पदाभिः सम्पन्ना वर्तते। अयि मित्राणि, हिमाचलस्य हिक्किमे उत्तुङ्गस्थले अथवा गुर्जर प्रान्तस्य गिरारण्येषु एकस्य मतदातुः कृते मतदानशालायाः स्थापनं भवेत्, अथवा अण्डमान निकोबार द्वीपानां शोम्पेन जनजातिः भवेत्, झारखण्डस्य बिरहोर जनजातिर्वा भवेत्, सर्वेषां निर्वाचने सहभागितायै प्रयतितमस्ति। अथ अयं बहुतरः प्रयासः निर्वाचने सुगमतायै समावेशितायै यदा क्रियते चेत् नूनं वयं मतदानं करिष्यामः। अपि च किन्न खलु भारतस्य मुख्यनिर्वाचनायुक्तानां राजीवकुमार महोदयानां माध्यमेन प्रत्यक्षं जानीमः किञ्चित्। 18 साल से लेकर 100 वर्ष से अधिक आयु की महिलाएं, PWD, थर्ड जेंडर सभी हमारे प्राउड मतदाता हैं और इस तरह हमारा रोल सर्वसमावेशी है, यानी इंक्लूसिव है। और पोलिंग को हम लगातार इंक्लूसिव और एक्सेसिबल यानी समावेशी और सुगम बना रहे हैं। चलचित्राभिनेता अमिताभ बच्चनः मम मतदानं मम कर्तव्यम् इति विषये। सबसे जरूरी काम मतदान। देश को सपोर्ट करते हैं, इसीलिए वोट करते हैं। मेरा वोट मेरी ड्यूटी। अधुना कालोऽयं श्रोतृभ्यः प्रश्नान् प्रष्टुं तथा च गताङ्के पृष्टस्य प्रश्नस्य उत्तरम् अस्मभ्यम् अग्रिमसोमवासरपर्यन्तम् अवश्यं लभेत। अपि च स्वनाम, आवाससङ्केतं, दूरभाषाङ्कं च लेखित्वा अवश्यं प्रेषयतु, येन भवदीय आवाससङ्केते भवतः प्रमाणपत्रं पुरस्कारं च प्राप्येत। भवन्तोऽस्मभ्यम् उत्तरं प्रेषयितुं शक्नुवन्ति 9999031950। अधुना प्रश्नः। मतदातृपञ्जीकरणप्रपत्रे अन्ये इति विकल्पं परिवर्त्य तृतीयं लिङ्गम् इति कस्मिन् वर्षे कृतमासीत्? 9उत्तर-2000तमे वर्षे, 14-2000तमे वर्षे, अन्तिमः विकल्पः 19-2000तमे वर्षे। एवं गतकार्यक्रमस्य विजेता वर्तते महाराष्ट्रतः काजल सारिपुत मेश्राम। सम्यक् उत्तरम् अस्ति eci.gov.in। भवद्भ्यो बहुशो वर्धापनानि। भारतीयनिर्वाचनायोगस्य सौजन्येन भवतां पुरस्कारः भवत्प्रदत्तावाससङ्केते शीघ्रमेव सम्प्रेषयिष्यते। बान्धवाः, निर्वाचनस्य समावेशनसम्बन्धे सुगमीकरणसम्बन्धे अद्य भवद्भ्यो नैकाः सूचनाः प्राप्ताः। अपि च एषा सूचना मतदातृरूपेण भवतां कृते उपादेयापि भवेत्। अस्तु, अधुना आपृच्छन्तां भवन्तः। पुनर्मिलामः अस्मिन्नेव दिने अस्मिन्नेव समये। नमस्कारः। जब जुड़े लोग से लोग, वोट से वोट बने, तब लोकतंत्र का सिस्टम। मतदाता जुड़ते जाए बने तब ऐसा नया कनेक्शन। मतदाता जंक्शन, हैशटैग मतदाता जंक्शन, मतदाता जंक्शन, हैशटैग